अभिवादये अहमस्मि नारायणदत्त मिश्रः अत्र भवताम् अत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः भारतीयान्तरिक्षानुसन्धानसङ्घटनम् अद्य निजाग्रणी प्रौद्योगिकीभूतं प्रक्षेप्यास्त्रं PSLV अर्थात् ध्रुवीयोपग्रह प्रक्षेप्ययानं C-34 इत्यनेन 20 उपग्रहाणाम् ऐतिहासिकं प्रक्षेपणम् अद्य 9:30 श्रीहरिकोटास्थ सतीश धवनान्तरिक्षानुसन्धानकेन्द्रात् विधास्यति। द्वितीयान्ताराष्ट्रिय योग दिवसावसरे प्रधानमन्त्रिणा नरेन्द्र मोदिना राष्ट्रस्य नेतृत्वं चण्डीगढतः विहितं। तत्र समायोजिते कार्यक्रमे तेन आरोग्यार्थं योगाभ्यासः सबलं प्रतिपादितः। तेनोक्तं च यत् योगः एव मुक्तिमार्गः, आजीविका सन्दर्भेपि योगमेव प्रयोक्तुं शक्यते। द्वितीयान्ताराष्ट्रिय योग दिवसस्य अवसरे सम्पूर्णेऽपि देशे 1,00,000+ कार्यक्रमेषु जनानाम् औघः अवर्तत, यत्र केन्द्रीय मन्त्रिभिः राज्याणां मुख्यमन्त्रिभिश्च भागो भजितः। सममेव दिव्याङ्गजनाः अपि योगकार्यक्रमेषु सम्मिलिताः जाताः। योगाभ्यासेन तैः सर्वेषां हृदयः विजितः। द्वितीयान्ताराष्ट्रिय योग दिवसावसरे संयुक्तराष्ट्रमहासचिवेन बान् की मूनेन जनाः अध्यर्थिताः यत् ते स्वस्थजीवनशैलीम् स्वीकुर्युः। सहैव सबलं प्रतिपादितं यत् जातिधर्मायुर्लिङ्गभेदादिकम् अपहाय ऐक्यस्य सङ्कल्पः अपि जनैः स्वीकर्तव्यः। संयुक्तराष्ट्रप्रमुखस्य सन्देशः भारतीयराजनैकेन विजयनाम्बियारेण संयुक्तराष्ट्रे समायोजिते विशेषविचारविमर्शकार्यक्रमे पठितः। अन्ताराष्ट्रिय योग दिवसस्य उपलक्ष्य दिल्लिस्थ संगीत नाटक अकादम्यां त्रिदिवसीय योग पर्व कार्यक्रमः समायोज्यते। अस्मिन् कार्यक्रमे प्रतिभा प्रह्लाद द्वारा योग नृत्ययोः मिथः संबंध विषये संवादः साधितः। तदीय शिष्यैः सममेव नृत्य प्रदर्शनेनापि कार्यक्रम सौष्ठवं वर्धितम्। संप्रति द्रुतवार्ताः। राष्ट्रपति श्री प्रणव मुखर्जी राष्ट्रपति भवने ह्यः योग दिवस समारोहस्य उद्घाटनम् अकरोत्। राष्ट्रपतिनोक्तं यत् योगः शरीर मस्तिष्कयोः स्वास्थ्यं संधारयितुम् अत्यावश्यकः विद्यते। योगगुरुणा स्वामी रामदेवेन अन्ताराष्ट्रिय योग दिवसावसरे फरीदाबादे 100,000 जनैः साकं योगाभ्यासः ह्यः विहितः। समारोहेस्मिन् भाजपादलस्य अध्यक्षः अमितशाहः अन्ये गणमान्याश्च पृथक् पृथक् क्षेत्रे योगासनानि अभ्यसितवन्तः। भारतमतिरिच्य निखिलेऽपि विश्वे योगस्य प्रभावः दृष्टिपथम् आयातः। न्यूयॉर्क, सिडनी, पेरिस नगराणां टाइम स्क्वेयर, हार्बर ब्रिज, एफिल टावर क्षेत्रेष्वपि योगप्रभावः प्रसृतः अवर्तत। NSG इति परमाण्वापूर्तिकर्तृसमूहे भारतस्य सदस्यता ग्रहण विषये इतोपि आशा संवर्धिता। साम्प्रतं यावत् सदस्यता मार्गे अवरोधभूतस्य चीन देशस्यापि स्वभावे नम्रता दरीदृश्यते। वृष्टिकारणेन पुनरेकवारं मुम्बय्यां जनजीवनं पर्याकुलितं सञ्जातं। जलापूरकारणेन प्रौद्योगिकी न्यूनताभिश्च स्थानीय रेलयातायातं दुष्प्रभावितम्। सिख मतानुयायिनां प्रथमसेनानायक बन्दा बहादुरस्य स्मृतौ वित्तमन्त्रिणा अरुणजेटलिना नानकशाही सिक्का इति मुद्रा प्रख्यापिता। बन्दा बहादुरस्य कार्यकालानन्तरं नानकशाही मुद्राणां पुनः प्रवर्तनं सञ्जायते। गतदिने जम्मूकश्मीरस्य कुपवाड़ा जनपदे सुरक्षाबलैः लश्करे तैयबा इत्यातङ्किगुल्मस्य शीर्षातङ्कवादी अबू अकाशा उर्फ हंजुल्ला निगडीकृतः। अन्येषामपि आतङ्कीनां निगडनार्थम् अभियानं प्रचाल्यते। बिहारस्य माध्यमिक परीक्षा प्रवञ्चना प्रकरणे पटना नागरिक न्यायालयेन लालकेश्वर प्रसाद सिन्हा उषयोः अग्रिम प्रतिभूति याचना प्रत्याख्याता। सद्य एव साहित्य अकादमी द्वारा ऐषमः बालसाहित्य पुरस्कारस्य युव साहित्यकार पुरस्कारस्य च घोषणा विहिता। संस्कृतभाषायाम् उत्कृष्ट रचनायाः कृते बालसाहित्य पुरस्कारः गुजरातस्य ऋषिराज जानिने, तस्य चामत्कारिकः चलदूरभाषः इति लघुकथायै युव साहित्यकार पुरस्कारश्च
ओडिशायाः डॉक्टर भारत भूषण रथाय तस्य वनवैभवम् इति पद्य संग्रह कृतये प्रदास्यते। भारत जिम्बाब्वे देशयोः मिथः क्रीडिष्यमाण तृतीय निर्णायक स्पर्धाम् अनुसृत्य त्रिसंख्याक विंशति विंशति क्रिकेट श्रृंखलां विजेतुम् उभयदलमद्य प्रयतिष्यते। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मंगलम्।